पद्मदलायताक्षी प्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरा वर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्थापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता। क्षीरसमुद्रराजतनया श्रीरङ्गधामेश्वरी दासीभूत समस्तदेववनितां लोकैकदीपाङ्कुरा मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरा त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रिया। लक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्था कोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं मङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते। विद्महे विष्णुपत्न्यै च धीमहि लक्ष्मी प्रचोदयात्। वाममद्याद्य वामं वाममद्य सवितः सवितरद्य वामं वाममद्य सवितः सवितः।